अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। पहलगाम क्षेत्रे संजातं कुत्सितम् आक्रमणम् अवलम्ब्य केन्द्रीय जलशक्ति मन्त्री उक्तवान् यत् पाकिस्तान देशाय कथमपि नैव प्रदास्यते जलबिन्दुकणं। तावत् कश्मीरे सेनायाः कार्याचरणम् आतङ्किद्वयस्यापि आवासाः ध्वस्तीकृताः। देशस्य 47 स्थानेषु 15 वृत्त्यवसरमेलायोजनम् अद्य। प्रधानमन्त्री नरेन्द्र मोदी 51,000 नवनियुक्तेभ्यः युवभ्यः प्रदद्यात् नियुक्तिपत्रम्। DRDO इति रक्षानुसन्धानविकाससङ्घटनेन स्क्रैमजेट इंजिन इत्येतस्य 1000 फलानि यावत् कृतं सफलं परीक्षणम्। हाइपरसोनिक इत्येतस्मिन् उपग्रह प्रक्षेपणे भविष्यति प्रयोगः। पाकिस्तान देशस्य क्वेटा स्थले बलूचिस्तान लिबरेशन आर्मी इत्येतस्य बृहत्तमम् आक्रमणम्। 10 पाकिस्तान सैनिकाः हताः इति सूचना। अन्ते तावत् पोप फ्रांसिस इत्येतस्य अन्तिमसंस्कारः अद्य। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः, ट्रम्प, ज़ेलेन्स्की इत्येते समेत्य अनेके राष्ट्राध्यक्षाः भवेयुः सम्मिलिताः। भारते तावत् राजकीयशोकः। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने दृश्य श्रव्य प्रणालिकया विभिन्नेभ्यः प्राशासनिकविभागेषु संस्थानेषु च नवनियुक्तेभ्यः भूयोपि 51 युवभ्यः नियुक्तिपत्राणि प्रदद्यात्। सहैव प्रधानमन्त्री कार्यक्रमे उपस्थितं जनसमूहमपि सम्बोधयेत्। ध्येयं यत् वृत्त्यवसरसर्जनाय उच्चप्राथमिकता प्रदानमुद्दिश्य प्रधानमन्त्रिणः प्रतिबद्धतायाः अन्तर्गतं 15 वृत्त्यवसरमेलाः देशे 47 स्थानेषु आयोजयिष्यन्ते, येन युवानः शक्तिमन्तः भूत्वा राष्ट्रियविकासे प्रभावी योगदानं कर्तुं समर्थाः भवन्तु। एतस्मिन् कार्यक्रमे देशतः चिताः नवकर्मचारिणः राजस्व, कार्मिक, लोकप्रतिदेवना, गृहमन्त्रालय, प्रैषविभागोच्च शिक्षा विभाग, रेलमन्त्रालय, श्रम, वृत्त्यवसर मन्त्रालयान् समेत्य केन्द्रप्रशासनस्य विभिन्नमन्त्रालयानां विभागानां च प्रतिनिधित्वेन कार्यं करिष्यन्ति। पहलगाम क्षेत्रे संजातस्य आतङ्क्याक्रमणस्य अनन्तरम् उपत्यकायां सेनायाः कठोरकार्याचरणं विधीयमानमस्ति। अत्र क्रमे शुक्रवासरे आतङ्कवादिद्वयस्य अपि आवासाः विस्फोटद्वारा ध्वस्तीकृताः। एतदनु त्रालस्थले आतङ्किनः आसिफ शेख इत्येतस्य, अनन्तनाग जनपदे च आदिल ठोकेर इत्येतस्य आवासाः विस्फोटं कृत्वा ध्वस्तीकृताः। तत्रैव पुलवामा स्थलस्य मुर्रान क्षेत्रे जैश ए मोहम्मद इत्येतस्य आतङ्किनः एहसान उल हक इत्येतस्य अपि आवासः ध्वस्तः। तावत् पुलवामा स्थले एव काचीपुरा क्षेत्रे लश्कर समूहस्य आतङ्किनः हारिस अहमद इत्येतस्य च आवासः धूलिसात् कृतः। तावत् विदेशमन्त्रालयेन अनुक्रमं द्वितीये दिने अपि विदेशिराजनयिकाः पहलगाम प्रकरणे सूचिताः। तावत् पहलगाम क्षेत्रे संजातस्य कुत्सितातङ्कवाद्याक्रमणस्य अनन्तरं केन्द्रप्रशासनेन भारत-पाकिस्तान मध्ये समाचरितः सिन्धुजलसन्धिः स्थगितः। एतत् निध्याय गतदिने गृहमन्त्रिणः अमितशाहस्य आवासे एकं महत्त्वपूर्णम् उपवेशनं समाचरितम्। अत्र उपवेशने जलशक्तिमन्त्री CR पाटिलः अथ अनेके वरिष्ठकेन्द्रीयमन्त्रिणः सम्मिलिताः अभवन्। ध्येयं यत् भारतेन औपचारिकपत्रं सम्प्रेष्य पाकिस्तान देशाय सिन्धुजलसन्धि निलम्बनपरा सूचना प्रदत्ता अस्ति। पहलगाम क्षेत्रे संजातम् आक्रमणम् आलक्ष्य केन्द्रीय जलशक्तिमन्त्री CR पाटिलः उक्तवान् यत् आतङ्किभिः धर्मं पृष्ट्वा यथा निर्दोषपर्यटकान् मारितवन्तः एषः गम्भीरविषयः अस्ति। ये जो हत्या हुई है, धर्म पूछ के हुई है, ये अत्यंत गंभीर प्रकार का एक काम हुआ है, निर्मम हत्या है।
पूरा देश कभी नहीं भूलेगा। अभी उनके साथ कोई भी संधि आज तक हुई होगी उस सभी संधि को रद्द कर देना चाहिए। ऐसा मुझे लगता है सरकार ने जो अभी जल संधि को रद्द कर दी है, एक अच्छा डिसीजन लिया है। तावत् जम्मूकश्मीरस्य मुख्यमंत्री उमर अब्दुल्ला सिंधु जलसन्धि निलम्बितपरं केन्द्रस्य निर्णयं समर्थितवान्। उमर अब्दुल्ला कथितवान् यत् वयं कदापि सिंधु जलसन्धि पक्षे नैव स्मः। Now, Government of India has taken some steps as far as Jammu and Kashmir is concerned. Let's be honest, we have never been in favor of the Indus Water Treaty. We have always believed that the Indus Water Treaty has been the most unfair document to the people of Jammu and Kashmir. तावत् पहलगाम क्षेत्रे संजातस्य आक्रमणस्य अनन्तरं गृहमन्त्रालयेन बृहत्तमः निर्णयः गृहीतः। तावत् केन्द्रीय गृहमन्त्री अमित शाह समेषां राज्यानां मुख्यमन्त्रिभिः समं वार्तां कृतवान्। सममेव गृहमन्त्रालयेन पाकिस्तान नागरिकेभ्यः विदेशगमनागमनानुमतिपत्रस्य निरस्तीकरणपरा सूचनापि प्रदत्ता। गृहमन्त्री मुख्यमन्त्रिणः निर्दिष्टवान् यत् ते तादृशानां भारते निवसतां नागरिकाणाम् अभिज्ञानं कृत्वा तान् पाकिस्तानदेशं प्रेषयेयुः। तत्रैव भारते निवसतां पाकिस्तानवासिनां हिन्दू नागरिकाणां विदेशगमनागमनानुमतिपत्रं नैव निलम्बितं भविष्यति। विदेशमन्त्रालयेन स्पष्टं प्रतिपादितं यत् भारतप्रशासनेन सद्यः प्रकाशितस्य विदेशगमनागमनानुमतिपत्रस्य निलम्बनपरकनिर्णयस्य कारणेन हिन्दू पाकिस्तान नागरिकाणां विदेशगमनागमनपत्रेषु कथमपि प्रभावः नैव भविष्यति, अथ एतानि यथावस्थमेव वैधानि भविष्यन्ति। अवधेयं यत् भारतप्रशासनेन पहलगाम आतङ्क्याक्रमणस्य अनन्तरं एप्रिल मासस्य 24 दिनाङ्के पाकिस्तान नागरिकेभ्यः विदेशगमनानुमतिपत्रप्रकाशनपरा सेवा तत्कालप्रभावेण निलम्बनार्थं निर्णयः गृहीतः आसीत्। तावत् विदेशमन्त्रालयस्य प्रवक्ता रणधीर जयसवालः वार्ताहरसम्मेलने स्पष्टं कृतवान् यत् मानवीयाधारेण प्रकाशितानि विदेशगमनपत्राणि नैव निलम्बितानि भविष्यन्ति इति। तत्रैव पूर्व भारतीय सेना प्रमुखः जनरल उपेन्द्रः द्विवेदी गतदिने जम्मूकश्मीरम् उपेत्य जम्मूकश्मीरस्य उपराज्यपालं मनोज सिन्हा इत्येतं मिलितवान्। मेलनावधौ मनोज सिन्हा इत्येषः पहलगाम क्षेत्रे सञ्जाते आतङ्क्याक्रमणे उत्तरदायिनः विरुध्य यथाशीघ्रं कठोरकार्याचरणार्थं कथितवान्। उपराज्यपालः एतदपि कथितवान् यत् देशः अस्माकं सेनायाः आरक्षिबलानां सशस्त्रसीमाबलानां च शक्तिपराक्रमे विश्वसिति। अत्र उपवेशने सेनाप्रमुखः जनरल उपेन्द्रः द्विवेदी अथ सेनायाः अन्ये प्रमुखाधिकारिणः सम्मिलिताः आसन्। तावत् भारतीयः सेनाप्रमुखः जनरल उपेन्द्रः द्विवेदी गतदिने एव जम्मूकश्मीरमुपेत्य सुरक्षास्थितेः समीक्षां कृतवान्। अत्रान्तरे भारतीयसेनाप्रमुखः तावत् तत्र सेनायाः वरिष्ठाधिकारिभिः अथ जम्मूकश्मीरस्य आरक्षिमहानिदेशकेन समं सम्मिल्य सुरक्षास्थितिं चर्चितवान्। दिल्ली आगमनात् प्राक् सेनाप्रमुखः उधमपुरस्थले उत्तरवर्ति सेनास्थलस्यापि निरीक्षणं कृतवान्। सेनाप्रमुखस्य एषा यात्रा आतङ्किविरोधे निर्णायककार्याचरणाय महत्त्वपूर्णः पदक्रमत्वेन सूच्यते। केन्द्रीय आयुष मंत्री प्रतापराव जाधवः उक्तवान् यत् अन्ताराष्ट्रिययोगदिवसायोजनार्थं सजताः विधीयमानाः सन्ति। अन्ताराष्ट्रिययोगदिवसावसरे न केवलं देशे प्रत्युत सम्पूर्णे अपि विश्वे कार्यक्रमाः आयोजयिष्यन्ते। सः इतोपि सूचितवान् यत् जून मासस्य 21 दिनाङ्के 100,000तः अपि अधिकस्थलेषु सामूहिकः योगः समाचरिष्यते। योगा के लिए पूरे जो संस्थानें हैं, जो भी इसमें योग गुरु है, योग टीचर है, हमारे जो आयुर्वेदा कॉलेज है, सभी के माध्यम से इसका प्रचार किया जा रहा है और 21 जून के दिन 1 लाख से ज़्यादा जगहों पर सामूहिक योगा किया जाएगा। रोमन कैथोलिक चर्च इत्येतस्य प्रमुखस्य पोप फ्रांसिस इत्येतस्य अन्तिमसंस्कारः अद्य रोम स्थलस्य सेंट मेरी मेजर बेसिलिका इत्यत्र भवेत्। अन्तिमसंस्कार प्रार्थना भारतीय समयानुसारं मध्याह्ने 1:30 वेटिकन सिटी स्थले सेंट पीटर्स स्क्वायर इत्यत्र समारभेत। अत्र जगतः राष्ट्राध्यक्षाः अथ प्रतिनिधयः तत्र दिवंगतेभ्यः श्रद्धाञ्जलिं समर्पयिष्यन्ति।
तावत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अपि तत्र अन्तिमसंस्कारे उपस्थिता भवेत्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।